श्रीमद्रामायणे बालकांडे चतुश्चत्वारिंशः सर्गः। सगत्वा सागरं राजा गंगयानुगतस्तदा प्रविवेशतलं भूमेः यत्र ते भस्मसात्कृताः। भस्मन् यथा प्लुते रामा गंगाया सलिलेन वै सर्वलोक प्रभुर्ब्रह्मा राजानमिदमब्रवीत्। तारिता नरशार्दूला दिवं याताश्च देववत् षष्टिः पुत्रसहस्राणि सगरस्य महात्मनः। सागरस्य जलं लोके यावत् स्थास्यति पार्थिवा सगरस्यात्मजास्तावत् स्वर्गे स्थास्यन्ति देववत्। यञ्च दुहिता ज्येष्ठा तव गंगा भविष्यति त्वत्कृतेन च नाम्नाथ लोके स्थास्यति विश्रुता। गंगा त्रिपथगा राजन् दिव्या भागीरथीति च त्रीन् पथो भावयन्तीति ततः त्रिपथगा स्मृता। पितामहानां सर्वेषां त्वमत्र मनुजाधिपा कुरुष्व सलिलं राजन् प्रतिज्ञामपवर्जया। पूर्वकेण हि ते राजन् तेनाति यशसा तदा धर्मिणां प्रवरेणापि नैष प्राप्तो मनोरथः। तथैवां सुमता तात लोके प्रतिमतेजसा गंगां प्रार्थयता नेतुं प्रतिज्ञानापवर्जिता। राजर्षिणा गुणवता महर्षि समतेजसा मत्तुल्यतपसा चैव क्षत्रधर्मस्थितेन च दिलीपेन महाभागा तव पित्रातितेजसा पुनर्न शङ्किता नेतुं गंगां प्रार्थयता नघा। सा त्वया समतिक्रान्ता प्रतिज्ञा पुरुषर्षभा प्राप्तोऽसि परमं लोके यशः परमसम्मतम्। यच्च गंगावतरणं त्वया कृतमरिन्दमा अनेन च भवान् प्राप्तः धर्मस्यायतनं महत्। प्लावयस्व त्वमात्मानं नरोत्तमसदोचिते सलिले पुरुषव्याघ्र शुचिः पुण्यफलो भव। पितामहानां सर्वेषां कुरुष्व सलिलक्रियां स्वस्तितेस्तु गमिष्यामि स्वं लोकं गम्यतां नृपा। इत्येवमुक्त्वा देवेशः सर्वलोकपितामहः यथागतं तथा गच्छत् देवलोकं महायशाः। भगीरथोऽपि राजर्षिः कृत्वा सलिलमुत्तमं यथाक्रमं यथा न्यायं सागराणां महायशाः। कृतोदकः शुची राजा स्वपुरं प्रविवेशः।
समृद्धार्थो रघुश्रेष्ठ स्वराज्यं प्रशशासः प्रमुमोदः लोकस्थं नृपमासाद्य राघव नष्टशोकः समृद्धार्थः बभूव विगतज्वरः एष ते रामगङ्गायाः विस्तरोभिहितो मया स्वस्ति प्राप्नुहि भद्रं ते संध्याकालोति वर्तते धन्यं यशस्यं आयुष्यं पुत्र्यं स्वर्ग्यं अतीव च यश्रावयति विप्रेषु क्षत्रियेष्वितरेषु च प्रीयन्ते पितरः तस्य प्रीयन्ते दैवतानि च इदमाख्यानमव्यग्रह गङ्गावतरणं शुभं यशृणोति च काकुत्स्थ सर्वान् कामानवाप्नुयात् सर्वे पापाः प्रणश्यन्ति आयुः कीर्तिश्च वर्धते इति श्रीमद्रामायणे बालकाण्डे चतुश्चत्वारिंशः सर्गः सम्पूर्णः।